वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अस्मि। अद्य आद्यन्तवदेकस्मिन् इति सूत्रस्य द्वितीयः पाठः मया अध्याप्यते। अस्य पाठस्य मुख्याः अंशाः एते वर्तन्ते। संक्षेपेण मया उच्यते। आदिवत्वे प्रयोजनं प्रत्यय निदाद्युदात्तत्वे वलादेरार्धधातुकस्येट् यस्मिन् विधिस्तदादित्वे अजाद्याट्त्वे अंतवद्विवचनान्त प्रगृह्यत्वे प्रयोजनं मिदचोन्त्यात् परः अचोन्त्यादि टी अलोन्त्यस्य येन विधिस्तदन्तत्वे इति एते अंशाः प्रधानतया अस्मिन् पाठ्यांशे भवन्ति। इदानीम् अस्य पाठस्य उपोद्घातः संक्षेपेण मया उच्यते। प्रथमतया इदं मया वक्तव्यम्, अस्मिन् पाठे आदिवत्वस्य प्रयोजनानि चत्वारि महाभाष्ये उक्तानि, एवम् अन्तवत्वस्य प्रयोजनानि पञ्च प्रोक्तानि महाभाष्यकारैः। तानि सर्वाण्यपि अत्र विव्रियन्ते। उपोद्घाते तु संक्षेपतः मया उच्यते। तत्र आदिवत्वे प्रयोजनं प्रत्यय निदाद्युदात्तत्वे इति वार्तिककारैः उक्तम्। आद्युदात्तश्च इति सूत्रेण प्रत्ययस्य आदिः उदात्तो भवति इति उक्तम्। कर्तव्यं तैत्तिरीयः इत्यादौ तत्र तव्यत् प्रत्ययस्य अनेकाच्त्वात् छप् प्रत्ययस्य ईयादेशानन्तरम् ईया इत्यस्य अनेकाच्त्वात् उभयत्र कर्तव्यं तैत्तिरीयः इत्यत्र आद्युदात्तश्च इति सूत्रेण प्रत्ययस्य आद्युदात्तत्वं सिद्ध्यति। परन्तु यत्र प्रत्ययः एकाच् भवति, औपगवः कापटवः इत्यादौ, उपगोः अपत्यं पुमान् कपटोः अपत्यं पुमान् इत्यत्र तत्र अण्प्रत्ययः कृतः, तस्य एकाच्त्वात् अनेकाच्त्वाभावात् तत्रस्थ एकस्य अकारस्य प्रत्ययादित्वं नास्ति इति कृत्वा कथं वा आद्युदात्तस्वरः प्राप्नोति इत्युक्तौ आदिवत्वात् तत्र एकस्यैव अकारस्य प्रत्ययादित्वात् तत्र आद्युदात्तस्वरः भवति इति प्रोक्तम्। एवं निदाद्युदात्तत्वेपि इदं प्रयोजनम् उक्तं महाभाष्यकारैः। तत्र ङित्यादिर्नित्यम् इति सूत्रेण ङिनिति प्रत्यये परे आद्युदात्तस्वरः विधीयते। तत्र उदाहरणं मया दीयते। अहि चुम्बकायनिः इति प्रयोगः। अहिचुम्बकस्य अपत्यं पुमान् इत्यर्थे अहिचुम्बकायनी इति स्थिते तत्र वस्तुतः फिन् प्रत्ययः कृतः। अहिचुम्बका आयनी इति स्थितम्। अहिचुम्बकशब्दस्य अनेकाच्त्वात् तत्र आद्युदात्तस्वरः भवति। परन्तु यत्र अनेकाच्त्वं नास्ति तत्र अयं दोषः प्रसज्यते। उदाहरणार्थं मया उच्यते। कृतिः इति प्रयोगः, गार्ग्यः इति प्रयोगः। तत्र गर्गस्य गोत्रापत्यं पुमान् इत्यर्थे यहि प्रत्यये अकारलोपे आदिवृद्धौ गार्ग् या इति स्थिते
तत्र ङिति प्रत्यये परे अत्र प्रातिपदिकं गार्ग् इति अनेकाचन अस्ति। तर्हि आद्युदात्तस्वरः कथं भवति? एवमेव क्रुधातोः क्तिन् प्रत्यये क्रूति इति स्थिते क्रू इत्यस्य एकाचकत्वात् अनेकाचकत्वाभावात् आद्युदात्तस्वरः कथं भवति इति तत्र आदिवद्भावेन एकस्यैव अचः शब्दस्य आदित्वं स्वीकृत्य स्वरः सिद्ध्यति। एवमेव आदिवत्वस्य अन्यान्यपि प्रयोजनानि वलादेरार्धधातुकस्येट् इति आर्धातुकस्येट् वलादेः इति इडागमः करिष्यति हरिष्यति इत्यादौ स्यात्, जोषिषतु मन्दिषतु इत्यादौ न स्यात् इति विवरणं तत्र विषय निरूपणावसरे मया उच्यते। एवं यस्मिन् विधिस्तदादित्वे इति प्रयोजनमप्युक्तं। श्रियः भ्रुवः इत्यत्र अस्प्रत्ययस्य अजादिप्रत्ययपरकत्वात् तत्र इयङादेशः भवति, उवङादेशश्च भवति। परन्तु यत्र श्रियौ भ्रुवौ इत्यत्र औ प्रत्ययस्य एकाल् रूपत्वेन तत्र अजादिप्रत्ययत्वाभावात् कथम् इयङ उवङौ स्तः इत्युक्तौ आदिवद्भावेन। एवं अजाद्याट्त्वे प्रयोजनमुक्तं भाष्यकारैः। ईक्षधातुः अनेकाल् भवति, अतः आडजादीनामिति सूत्रेण तत्र आडागमः सम्पन्नो भवति। विवरणं मया उच्यते। ईक्षधातोः लुङि प्रथमपुरुषैकवचने तप्रत्यये च्लिप्रत्यये सिजादेशे धातोः अनेकाल्त्वात् आडजादीनामिति सूत्रेण आडागमः भवति, ऐक्षिष्टा इति रूपं भवति। परन्तु अध्यैष्टा इति रूपं तु न सिद्ध्येत्। अधिपूर्वक इङ् धातोः लुङि प्रथमपुरुषैकवचने तप्रत्यये अध्यैष्टा इति तत्र धातौ केवलम् इकारः शिष्टः भवति। तत्र केवलम् अज्रूपः धातुः, अजादित्वं कथं वा तस्य भवेत् धातोः इत्युक्तौ आदिवद्भावेन। एवं अन्तवद्विवचनान्तप्रगृह्यत्वे प्रयोजनम् इति अन्तवद्भावस्य क्रमशः प्रयोजनानि प्रोक्तानि भाष्यकारैः। पचेते पचेथे इत्यादौ तत् इदम् उदाहरणं भवितुमर्हति। तत्र ईदूदेद्विवचनं प्रगृह्यम् इत्यस्य ईदाद्यन्तं यद्विवचनं तत् प्रगृह्यसंज्ञकं स्यात् इत्युक्तौ पचेते इति इत्यवस्थायां तत्र आतां प्रत्ययः कृतः। आतां प्रत्ययस्य टिभागस्य एत्वे पचेते इति रूपं भवति। एवञ्च एजन्त द्विवचनं यतः तत्र अच् द्वयं वर्तते आते इत्यस्मिन्, एवम् आथे इत्यस्मिन्नपि पचेथे इत्यत्र अच् द्वयं वर्तते इति कृत्वा एजन्तं द्विवचनं भवति इति कृत्वा ईदूदेद्विवचनं प्रगृह्यम् इति प्रगृह्यसंज्ञा भवति, प्रकृतिभावश्च भवति। पचेते इति पचेथे इति रूपे भवतः। परन्तु खट्वे इति माले इति इत्यत्र केवलं द्विवचनम् इत्युक्तौ ईकारः स्थितः, तस्य ईकारान्तत्वं कथं वा भवेत् अन्तवद्भावेन। एवं अन्यत् प्रयोजनं महाभाष्यकारैः उक्तं मिदचोन्त्यात् परः इति। वनानि कुण्डानि इति एकं मया विव्रियते। वनशब्दात् जस् प्रत्यये शीयादेशे नपुंसकस्य झलचः इति सूत्रेण तत्र नुमागमः कार्यः। तत्र किमुक्तं? झलन्तस्य अजन्तस्य च क्लेबस्य नुमागमः विहितः। वनशब्दे द्वौ अचौ स्तः इति कृत्वा अजन्तत्वसम्भवात् तत्र नुमागमः भवति। परन्तु तानि यानि इत्यादौ ता इ या इ इत्यत्र एकाच्कत्वेन अजन्तत्वाभावात् कथं नुमागमः इत्युक्तौ अन्तवद्भावेन। एवं कुर्वाते इत्यादौ अचोन्त्यादिटी इति सूत्र सहकारेण
किमुच्यते तत्र टितात्मनेपदानां टेरे इति सूत्रेण टेः एत्वम् उच्यते। कुर्वाते इत्यत्र आतां प्रत्ययस्य टिभागस्य एत्वम् उच्यते। अचोन्त्यादि टी इत्यस्य कोऽर्थः अचां मध्ये योऽन्त्यः स आदिः यस्य तत् टिसंज्ञं स्यात् इति। आतां प्रत्यये अच् द्वयं वर्तते इति कृत्वा अचां मध्ये यो अन्त्यः इत्युक्तौ तत्र वर्तते। परन्तु कुरुते इत्यादौ तप्रत्ययः तत्र एक एव अच् वर्तते। अचां मध्ये यो अन्त्यः अच् इत्युक्तौ स एव अकारः एक एव अकारः अन्त्यः कथं भवति अन्तवद्भावेन। एवं अलोन्त्यस्य इति परिभाषा संबंधेन सुपिचा इति सूत्रेण दीर्घः विधीयते। अदन्तस्य अङ्गस्य दीर्घः स्यात् ययादौ सुपिपरे इति। तत्र घटशब्दात् भ्यां प्रत्यये घट इत्यस्य अनेकाच्कत्वात् ह्रस्वाकारान्तत्वेन तत्र दीर्घः भवति, घटाभ्यामिति रूपं भवति। परन्तु आभ्यामिति रूपं कथं सिद्ध्येत्? तत्र आभ्यामिति स्थिते एक एव अकारः प्रातिपदिकरूपेण अवशिष्टः, तस्यैव ह्रस्वाकारान्तत्वं कथं वा भवेत् इत्युक्तौ अन्तवद्भावेन। एवं येन भितिस्तदन्तत्वे प्रयोजनमित्यप्युक्तं चेयं जेयम् इत्यादौ चिधातोः अचोयत् इति सूत्रेण यत्प्रत्ययः भवति। कुतः? अजन्तधातोः यत्प्रत्ययः भवति। चिधातोः अनेकाल्त्वात् अजन्तत्वात् तत्र यत्प्रत्ययः भवति चेयम् इत्यादि रूपाणि भवन्ति। परन्तु अधिपूर्वक इङ् धातोः अजन्तत्व प्रयुक्त यत्प्रत्ययः कथं सिद्ध्येत्? तत्र एक एव इकारः अस्ति, तस्मिन्नेव इकारे अजन्तत्वं कथं स्यात् इत्युक्तौ तत्र अन्तवद्भावेन सिद्ध्यति इति। एते आहत्य नव प्रयोजनानि अस्य सूत्रस्य प्रतिपादितानि वर्तन्ते। इदानीम् आदिवत्वे प्रयोजनानि मया उच्यन्ते। प्रत्यय ङिनिदाद्युदात्तत्वे इति वार्तिकम्। तत्र आद्युदात्तश्च इति सूत्रेण प्रत्ययस्य आदिरुदात्तो भवति इति उच्यते। तच्च आद्युदात्तत्वं कुत्र स्यात्? कर्तव्यं तैत्तिरीयः इत्यादेव स्यात्। कथमित्युक्तौ कृञ् धातोः तव्यत्तव्यानीयरः इति सूत्रेण तव्यत् प्रत्यये कृ तव्या इति स्थिते सार्वधातुकार्धधातुकयोः सूत्रेण गुणे कर्तव्यम् इति रूपं भवति। तत्र तव्यप्रत्यये अच् द्वयस्य सद्भावात् प्रत्ययस्य आदिरुदात्तो भवति इति स्वरसिद्धिः तत्र भवति। एवं तैत्तिरीयः इत्यत्रापि तित्तिरिशब्दात् तेन प्रोक्तमिति अर्धे तत्र तित्तिरि वरतन्तु खण्डिकोखात् छणु इति सूत्रेण छण् प्रत्यये तित्तिरिणा प्रोक्तम् इत्यर्थे अण् प्रत्यये तत्र किं भवति? तित्तिरिणा प्रोक्तम् अधीते इत्यर्थे छण् प्रत्यये तित्तिरि छा इति स्थिते कथं भवति? णित्वात् तद्धितेष्वचामादेः इति सूत्रेण आदिवृद्धौ तैत्तिरि छा इति स्थिते आयनेयी नीयः फडगचकां प्रत्ययादीनां सूत्रेण ई आदेशे तैत्तिरि ईया इति स्थिते इदानीम् ईय प्रत्यये अच् द्वयस्य सद्भावात् तत्र प्रत्ययस्य आदिः उदात्तः भवति। परन्तु औपगवः कापटवः इत्यत्र न स्यात्। उपगोः अपत्यं पुमान् कपटोः अपत्यं पुमान् इत्यत्र तत्र अण् प्रत्ययस्य केवल एकाज्रूपत्वेन प्रत्ययस्य आदिरुदात्तो भवति इत्यर्थक आद्युदात्तश्च इति सूत्रेण प्रत्ययादिस्वरः न स्यात्। आदिवत्वस्वीकारे तु सिद्ध्यति। तत्र एकस्यैव अण् प्रत्ययगत अकारस्य प्रत्ययादित्वम् आदिवद्भावेन सिद्ध्यति इति कृत्वा तत्र स्वरः सिद्ध्यति। एवं नित्यादिर्नित्यम् इत्यत्रापि आदिवत्वस्य प्रयोजनं भाष्यकारैः प्रदर्शितम्। अहिचुम्बकस्य अपत्यं पुमान् इत्यर्थे प्राचामवृद्धात् फिन् बहुळमिति सूत्रेण फिन् प्रत्यये तस्य आयन्नादेशे अहिचुम्बका आयनीति स्थिते यस्येति च सूत्रेण अकारलोपे अहिचुम्बकायनिः इति रूपं भवति। तत्र फिन् प्रत्ययः अतः निति प्रत्यये परे तत्र अहिचुम्बकशब्दे आदिवर्णस्य
उदात्तस्वरः भवति। एवम् अग्निवेशस्य गोत्रापत्यं पुमान् इत्यत्रापि गर्गादिभ्यो यञि सूत्रेण यञि प्रत्यये अग्निवेशशब्दे अनेकाचां सत्वात् तत्रापि आद्युदात्तस्वरः भवति। परन्तु गार्ग्यः कृतिः इत्यत्र आदिवत्वस्वीकारे अभावे तत्र गार्ग्यः कृतिः इत्यत्र आद्युदात्तस्वरः न स्यात्। यदि आदिवत्वं स्वीक्रियते तदैव तत्र आद्युदात्तस्वरः सिद्ध्यति। गर्गस्य गोत्रापत्यं पुमान् इत्यर्थे गर्गादिभ्यो यञि सूत्रेण यञि प्रत्यये गर्गाया इति स्थिते आदिवृद्धौ गार्गाया इति स्थिते यस्येति च सूत्रेण अकारलोपे गार्गुया इति स्थिते अत्र एकस्यैव अचः सत्वात् तत्र शब्दादित्वं तस्मिन्नेव एकस्मिन् अचि कथं भवेत् इत्युक्तौ आदिवद्भावेन। एवमेव कृतिः इत्यत्रापि कृञिधातोः क्तिन् प्रत्यये एकस्मिन् अनुवर्णे शब्दादित्वं भवति इति कृत्वा तत्रापि आद्युदात्तस्वरः सिद्ध्यति। एवञ्च आदिवत्वस्वीकारे इदं प्रथमं प्रयोजनम्। एवम् आदिवत्वस्य द्वितीयं प्रयोजनमुच्यते वलादेरार्धधातुकस्येट् इति। आर्धधातुकस्येट् वलादेः इति नाम अर्थात् वलादेरार्धधातुकस्य इडागमः स्यादिति। अयम् इडागमः आदिवत्वा अस्वीकारे करिष्यति हरिष्यति इत्यादयः स्यात्। कृञिधातोः रुटि तिप्रत्यये स्यतासील् रुलुटोः सूत्रेण स्यप्रत्यये कुरु स्यातीति स्थिते इदानीं वलादिः आर्धधातुक प्रत्ययः इत्युक्तौ स्यप्रत्ययः। अतः तस्य इडागमः भवति इस्या इति भवति। अनन्तरं गुणे करिष्यति इति भवति। एवं हृञ्हरणे इत्यस्मात् धातोः हरिष्यति इत्यपि रूपं भवति। कुतः तत्र स्यप्रत्ययस्य अनेकाल्त्वेन वलादित्वात्। परन्तु अयम् इडागमः जोषिषतु मन्दिषतु इत्यादौ लेटि न स्यात् यदि आदिवत्वं न स्वीक्रियते। पुनरेकवारम् उच्यते आदिवत्वस्वीकारे वा अस्वीकारे वा करिष्यति हरिष्यति इत्यादौ इडागमः सिद्ध्यति। परन्तु आदिवत्व अस्वीकारे जोषिषतु मन्दिषतु इत्यादौ लेटि इडागमः न स्यात्। जुषि प्रीतिसेवनयोः इत्यस्मात् धातोः लेटि प्रथमपुरुषेकवचने तिप्रत्यये लोपे अडागमे सिप्रत्यये जोष स आ तु इत्यवस्थायाम् इदानीं सिप्रत्यये केवलं सकारः अवशिष्टः, केवलं वल् रूपः। वलादित्वं कथं स्यात्? वलादित्वाभावे इडागमः कथं स्यात्? अतः आदिवद्भावः स्वीकार्यः। आदिवत्वे तस्मिन्नेव एकस्मिन् सकारे वल् रूपे वलादित्वस्वीकारात् इडागमः सिद्ध्यति। एवं मन्दिषतु इत्यत्रापि सिपः सकारस्य इडागमः सिद्ध्यति। आदिवत्वस्य तृतीयं प्रयोजनम् इदानीं प्रतिपाद्यते। यस्मिन् विधिस्तदादित्वे प्रयोजनम् इति वार्तिकम्। यस्मिन् विधिस्तदावल्ग्रहणे इति पाणिनिसूत्रं परिभाषा इति स्वीक्रियताम्। यस्मिन् विधिस्तदावल्ग्रहणे इति परिभाषा। अयमर्थः सप्तम्यन्ते अल्ग्रहणे विशेषणीभूते सति यो विधिरारभ्यते स तस्य बाधको भवति इति तस्याः परिभाषायाः अर्थः। अचिस्नुधातुभ्रुवां योर्यङ् उवङ्गौ इति सूत्रेण इयङ्गादेशः उवङ्गादेशश्च विधीयते। तत्र अचि इति सप्तम्यन्तमस्ति। अङ्गस्य इत्यधिकारः, अतः तेन प्रत्यये परे इत्यर्थः लब्धः। प्रत्यये इत्यस्मिन् अचि इति विशेषणम्, अतः तदादिविधिः अजादौ प्रत्यये परे इत्यर्थः लब्धः। स्नु प्रत्ययस्य इवर्णो वर्णान्त धातोः भ्रू इत्यस्य च अजादौ प्रत्यये परे इयङ्गुवङ्गौ स्तः इति सूत्रस्य अर्थः। तौ च इयङ्गुवङ्गौ श्रियः भ्रवः इत्यत्रैव स्याताम्। श्री शब्दात्
पंचम एकवचने भ्रू शब्दात् पंचम एकवचने ङसि प्रत्यये श्री अस् भ्रू अस् इति स्थिते तत्र असः अनेकाल्त्वात् अजादित्व संभवात् इयङादेशे श्रियः इति भवति उवङादेशे भ्रुवः इति भवति परन्तु एतौ इयङ उवङौ श्रियौ भ्रुवौ इत्यत्र न स्याताम् श्री औ भ्रू औ इति स्थिते तत्र प्रत्ययः औ इति केवलम् अज्रूपः प्रत्ययः अजादिः कथं भवेत् इत्युक्तौ आदिवद्भावेन तत्र अजादित्व संभवात् इयङ उवङौ स्तः श्रियौ भ्रुवौ इति रूपे सिद्ध्यतः आदिवत्व स्वीकारे दोषः नास्ति इति प्रतिपादितम् आदिवत्वस्य चतुर्थं प्रयोजनं वार्तिककारैः एवमुक्तम् अजाद्याट्त्वे प्रयोजनम् इति आडजादीनामिति सूत्रेण अजादि धातूनां तत्र आडागमः विहितः तत्र ङिति लकारे परे आडागमः भवति ऐक्षिष्ट ऐहिष्ट इत्यादौ आडागमः सिद्ध्यति ईक्षधातोः लुङि प्रथमपुरुषेकवचने आत्मनेपदत प्रत्यये चिलिलुङि इति सूत्रेण चिलिप्रत्यये चिलेस्सिचु इति सूत्रेण सिजादेशे ईक्ष स ता इति स्थिते अडागमे ईक्ष इस् ता इति जाते इदानीम् आडजादीनामिति सूत्रेण ईक्षधातोः अनेकाल्त्वात् अजादित्वात् आडागमः सिद्ध्यति आ ईक्ष इति जाते आटश्चेति वृद्धौ ऐक्षिष्टा इति रूपं भवति एवं एह धातोरपि अनेकाल्त्वात् तत्रापि आडजादीनामिति आडागमः सिद्ध्यति आटश्चेति वृद्धौ ऐहिष्टा इति रूपं सिद्ध्यति परन्तु अयम् आडागमः अध्यैष्टा इत्यत्र न स्यात् यदि आदिवत्वं न स्वीक्रियते अधिपूर्वक इङ् धातोः लुङि प्रथमपुरुषेकवचने तप्रत्यये तत्रापि त्रिलुङि सूत्रेण चिलिप्रत्यये सिजादेशे अधि इ सु त इत्यवस्थायां तत्र धातोः केवलम् इकाररूपत्वं वर्तते अज्रूपत्वं वर्तते अजादित्वं नास्ति अजादित्वाभावे आडजादीनामिति सूत्रेण आडागमः कथं सिद्ध्येत् अतः आद्यन्तवदेकस्मिन् इति सूत्रेण आदिवद्भाव स्वीकारात् एकस्मिन् असहाये तस्मिन् इकारे आदिवत्व स्वीकारात् अर्थात अजादित्व स्वीकारात् आडजादीनामिति सूत्रेण आडागमः सिद्ध्यति अधि आ इ सु त इत्यवस्थायाम् आटश्चेति वृद्धौ अधि ऐ सु त इत्यवस्थायाम् यणादेशे अध्यै सुत इत्यवस्थायाम् आदेशप्रत्ययोः सूत्रेण षत्वे ष्टुनाष्टुः इति ष्टुत्वे अध्यैष्टा इति रूपं भवति आदिवत्वस्वीकारस्य इदमन्तिमं प्रयोजनम् इदानीम् अन्तवद्भावस्य प्रयोजनानि उच्यन्ते तत्र प्रथमं प्रयोजनम् अन्तवद्विवचनान्तप्रगृह्यत्वे प्रयोजनम् इति वार्तिकम् ईदाद्यन्तं यद्विवचनं तत्प्रगृह्यं स्यात् इति ईदूदेद्विवचनं प्रगृह्यम् इति सूत्रस्य अर्थः एषा च प्रगृह्य संज्ञा पचेते इति पचेथे इति इत्यादावेव स्यात् कुतः तत्र पच धातोः आतां प्रत्यये शपि अनन्तर कार्येषु कृतेषु पचेते इति भवति आताम् आते इति भवति तत्र पश्यन्तु आते इति द्विवचनम् ईकारान्तम् ऊकारान्तम् एकारान्तं च द्विवचनं प्रगृह्यं स्यात् इति सूत्रार्थः किल अत्र एकारान्तं द्विवचनं भवति इति कृत्वा अत्र प्रगृह्य संज्ञा सिद्ध्यति एवं पचेथे इति इत्यत्रापि आथां प्रत्ययेपि प्रगृह्य संज्ञा सिद्ध्यति परन्तु खट्वे इति माले इति इत्यादौ प्रगृह्य संज्ञा न सिद्ध्येत् यदि अन्तवत्वं न स्वीक्रियते अन्तवत्वा स्वीकारे खट्वे इत्यत्र खट्वा शब्दात् औ प्रत्यये औङ्ग आपः सूत्रेण शी आदेशे खट्वा इति जाते
अत्र ईकार एव द्विवचनम् अनन्तरम् आद्गुणे खट्वे इति जाते एकार एव द्विवचनम् एकारान्तं द्विवचनं न भवति इति कृत्वा अत्र प्रगृह्य संज्ञा न स्यात् आद्यन्तवदेकस्मिन् इति सूत्रेण अन्तवत्वस्वीकारे तु ये इत्यस्मिन् द्विवचने एकारान्तत्वं सम्भवति इति कृत्वा तत्र प्रगृह्य संज्ञा सिद्ध्यति अन्तवत्वस्य द्वितीयं प्रयोजनम् उच्यते मिदचोन्त्यात् परः प्रयोजनम् इति वार्तिककारैः उक्तम् मिदचोन्त्यात् परः इति सूत्रस्य अयमर्थः अचां मध्ये यो अन्त्यः तस्मात् परः तस्यैव अन्तावयवो मित् स्यात् इति कुण्डानि वनानि इत्यादौ मित् संज्ञकः नुमागमः सिद्ध्यति कथं कुण्डशब्दात् जस् प्रत्यये वनशब्दात् जस् प्रत्यये जससोऽसिः सूत्रेण शी आदेशे कुण्ड इ इति स्थिते तत्र नपुंसकस्य जलचः इति नुमा भाव्यम् कुण्डशब्दे अच् द्वयं वर्तते अतः अचां मध्ये यो अन्त्यः इत्युक्तौ अन्त्यः अकारः वर्तते तस्य अवयवत्वेन नुमागमः भवति कुण्डन् इ वनन् इ इति जाते सर्वनामस्थाने च संबद्धौ इति सूत्रेण उपधादीर्घे कुण्डानि वनानि इत्यादि रूपाणि सिद्ध्यन्ति परन्तु अन्तवत्व अस्वीकारे तानि यानि इत्यादि रूपाणि न सिद्ध्येयुः कुतः इत्युक्तौ तद् शब्दात् प्रथमा विभक्ति बहुवचने जस् प्रत्यये तद् जस् इति स्थिते जससोऽसिः इति सूत्रेण सी आदेशे तत्र तद् इ इति स्थिते त्यदादीनामः इति सूत्रेण अत्वे अतो गुणे सूत्रेण पररूपे ता इ एवं या इ इति जाते तस्मिन् प्रातिपदिके ता इत्यस्मिन् अथवा या इत्यस्मिन् एक एव अच् वर्तते अचां मध्ये यो अन्त्यः अच् इत्युक्तौ स एव अकारः अन्त्यः कथं भवेत् अन्त्यत्वाभावे नुमागमः कथं भवेत् नुमागमाभावे तानि यानि इति रूपाणि कथं सिद्ध्येयुः अतः अन्तवत्वं स्वीक्रियते अन्तवत्वस्वीकारे च तस्मिन्नेव अकारे अचां मध्ये यो अन्त्यः इति अन्त्यत्वं स्वीक्रियते इति कृत्वा तत्र नुमागमः सिद्ध्यति अन्तवत्वस्य तृतीयं प्रयोजनम् इदानीम् उच्यते अचोन्त्यादि टि प्रयोजनम् इति वार्तिकम् अचोन्त्यादि टि इति सूत्रम् अचां मध्ये यो अन्त्यः सः आदिः यस्य तत् टिसंज्ञं स्यात् इति सूत्रस्य अर्थः तत्र कुर्वाते कुर्वाथे इत्यत्र अचोन्त्यादि टि इति सूत्र संयोगेन टित आत्मनेपदानां टेरे इति सूत्रेण टेः यत्वं सिद्ध्यति तथा हि कृञ् धातोः लटि प्रथम पुरुष द्विवचने आत्मनेपद आतां प्रत्यये वु विकरणे कृते अनंतर धातुकार्यादिषु कृतेषु कुर्वाते इति रूपं भवति एवं आतां प्रत्यये कुर्वाथे इत्यपि रूपं भवति तत्र आतां प्रत्यये टिभागः इत्युक्तौ आम् भवति कथम् अचां मध्ये यो अन्त्यः इत्युक्तौ आतां प्रत्यये द्वौ अचौ स्तः अतः अचां मध्ये यो अन्त्यः इत्युक्तौ अन्त्यः आकारः सः आदिः यस्य तत् इत्युक्तौ आं भवति तस्य टिसंज्ञा भवति टिसंज्ञायां टित आत्मनेपदानां टेरे इति सूत्रेण एत्वं भवति आताम् आते भवति कुर्वाते इति रूपं भवति एवं आथां प्रत्ययेपि आं टिभागः भवति अतः तस्य एत्वे आताम् आथे भवति
परन्तु इदं टेरेत्वं कुरुते कुर्वे इत्यत्र न स्यात्। कृञ्धातोः लटि प्रथमपुरुष एकवचने तप्रत्यये तत्र टितात्मने पदानां टेरे सूत्रेण टेरेत्वे ता ते भवति, परन्तु ता इत्यस्मिन् टिभागः इत्युक्तौ अकारः इति वक्तव्यं। परन्तु अचां मध्ये यो अन्त्यः इत्युक्तौ सः एकः अकारः अन्त्यः कथं भवति? अन्त्यत्वाभावे टिसंज्ञकः कथं भवति? टिसंज्ञायाः अभावे टेरेत्वं कथं भवति इति प्रश्नः। एवं कुर्वे इत्यत्रापि कृञ्धातोः लटि उत्तमपुरुषे एकवचने हिट् प्रत्यये कृ इति स्थिते तत्रापि प्रत्ययस्य टिभागः इत्युक्तौ स एव इकारः इति वक्तव्यं। प्रत्यये एव इकारः, तस्य टिभागः इत्युक्तौ इकार एव इति वक्तव्यं। तत्रापि एक एव अच् वर्तते, अचां मध्ये यो अन्त्यः इत्युक्तौ सः इकारः कथम् अन्त्यः भवेत्? अतः उभयत्र तप्रत्यये अकारस्य इप्रत्ययस्य अन्तवद्भावेन अन्त्याच् भवति इति कृत्वा सः अकारः अन्त्याच् भवति कुरुते इत्यत्र, सः इकारः कुर्वे इत्यत्र अन्त्याच् भवति। अतः अचां मध्ये यो अन्त्यः सः आदिः यस्य तत् इत्युक्तौ स एव भागः, स एव अकारः इकारश्च इति कृत्वा तस्य टिसंज्ञायां टितात्मने पदानां टेरे इति सूत्रेण टेः यत्वं भवति कुरुते कुर्वे इति रूपे सिद्ध्यतः। अन्तवत्वस्वीकारस्य इदं चतुर्थं प्रयोजनम् इदानीम् उच्यते, अलोन्त्यस्य प्रयोजनम् इति। अलोन्त्यस्य इति सूत्रस्य अयमर्थः षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति। सुबिच इति सूत्रं दीर्घविधायकं सूत्रम्। अत्र सुबिच इति सूत्रस्य अयमर्थः अदन्तस्य अङ्गस्य दीर्घः स्यात् ययादौ सुपि परे इति। पटाभ्यां घटाभ्याम् इत्यादौ सुबिच इति सूत्रेण दीर्घः सिद्धो भवति। पटशब्दात् घटशब्दाच्च तृतीयाद्विवचने भ्यां प्रत्यये पटाभ्यां घटाभ्याम् इति स्थिते तत्र पटशब्दे अच्द्वयमस्ति, घटशब्दे अच्द्वयमस्ति। अतः ह्रस्वाकारान्तं यदङ्गम् इत्युक्तौ पटशब्दः भवति, घटशब्दः भवति। पटशब्दे अकारः अन्तः भवति, घटशब्दे अकारः अन्तः भवति। अतः ह्रस्वाकारान्तम् अङ्गं पट इति, ह्रस्वाकारान्तम् अङ्गं घट इति। अतः सुबिच इति सूत्रेण उभयत्र दीर्घे पटाभ्यामिति रूपं भवति, एवं घटाभ्याम् इत्यपि रूपं भवति। यदि अन्तवत्वं न स्वीक्रियते तर्हि आभ्याम् इत्यत्र अयं दीर्घः न स्यात्। कथम्? इदं शब्दात् तृतीयाद्विवचने भ्यां प्रत्यये इदं भ्याम् इति स्थिते मकारस्य त्यदादीनामः इति सूत्रेण अत्वे, अतो गुणे इति सूत्रेण पररूपे, इदा भ्याम् इति स्थिते हलिलोपः इति सूत्रेण इद शब्दगत इद् इत्यस्य लोपे अभ्याम् इति जाते। इदानीं सुबिच इति सूत्रेण दीर्घे आभ्याम् इति रूपं भवति, परन्तु अत्र अङ्गम् आ इति केवलम् अकारः प्रातिपदिकत्वेन अवशिष्टः। ह्रस्वाकार एव अङ्गम्, ह्रस्वाकारान्तम् अङ्गं कथं भवति? ह्रस्वाकारान्तत्वाभावे सुबिच इति दीर्घः कथं भवति? सुबिच इति दीर्घस्य अभावे आभ्याम् इति रूपं कथं भवति? इदानीम् इदम्
एकवारम् अत्र मया वक्तव्यं भवति। सुपिचा इति सूत्रे तत्र अतो दीर्घो यञि इति सूत्रम् अनुवर्तते, अतः इत्यस्ति, तच्च अतः इति अंगस्य इत्यस्य विशेषणम् अदन्तस्य अंगस्य इत्यर्थः। किमर्थं मया उक्तम् इत्युक्तौ अलोन्त्यस्य इति सूत्रसहकारेण यः अर्थः सम्पन्नः तादृश अर्थविशिष्ट सुपिचा इति सूत्रेण आभ्याम् इत्यत्र दीर्घः न स्यात्। कुतः? ह्रस्वाकारान्तत्वाभावात्। यदि आद्यन्तवदेकस्मिन् इति सूत्रेण अन्तवद्भावः स्वीक्रियते तर्हि स एव ह्रस्वः अकारः ह्रस्वाकारान्तः भवति इति कृत्वा तत्र सुपिचा इति सूत्रेण दीर्घः सिद्धो भवति, आभ्यामिति रूपं सिद्धं भवति। अन्तवत्वस्य अन्तिमं पंचमं प्रयोजनम् इदानीम् उच्यते। येन विधिस्तदन्तत्वे प्रयोजनम् इति वार्तिकम्। येन विधिस्तदन्तस्य इति सूत्रस्य अयमर्थः विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति। अचोयतु इति यत्प्रत्यय विधायकं सूत्रम्। अचः यत् इति पदच्छेदः धातोः इत्यधिक्रियते, धातोः इत्यस्य अचः इति विशेषणम्। अजन्तात् धातोः यत्प्रत्ययः स्यात् इति सूत्रस्य अर्थः। अयं यत्प्रत्ययः चेयं जेयम् इत्यत्र सिद्धो भवति। चीचयने जिजये इति आभ्यां धातुभ्यां यत्प्रत्ययः सम्पन्नो भवति। कुतः? चिप् धातोः अनेकाल्त्वात् अजन्तत्वात् तत्र यत्प्रत्यये सार्वधातुकार्धातुकयोः इति गुणे चेयमिति रूपं भवति। एवं जिधातोः अनेकाल्त्वात् अजन्तत्वात् अचोयतु इति सूत्रेण यत्प्रत्यये सार्वधातुकार्धातुकयोः इति गुणे जेयमिति रूपं भवति। परन्तु अन्तवत्वस्य अस्वीकारे येयम् अध्येयम् इति तु न स्यात्। तत्र इण्गतौ इत्यस्मात् धातोः अचोयतु इति सूत्रेण यदि यत्प्रत्ययः क्रियते तर्हि अनन्तरं सार्वधातुकार्धातुकयोः इति गुणे येयम् इति रूपं भवति। परन्तु सः धातुः इ इति अज्रूपः। अजन्तः धातुः कथं भवति? अजन्तत्वाभावे अचोयतु इति सूत्रेण यत्प्रत्ययः कथं भवति? यत्प्रत्ययाभावे येयम् इति रूपं कथं भवति? अन्तवत्वस्वीकारे तु तस्मिन्नेव इण् धातोः इकारे अजन्तत्वसद्भावात् यत्प्रत्ययः सिद्धो भवति। एवमेव अधिपूर्वक इङ् धातोरपि अचोयतु इति सूत्रेण यत्प्रत्यये अध्येयम् इति रूपं भवति। परन्तु अत्रापि इङ् धातोः केवलम् इकारः अवशिष्टः, अज्रूपः। अजन्तत्वं कथं वर्तते? अजन्तत्वाभावे अचोयत् इति यत्प्रत्ययः कथं भवति? यत्प्रत्ययाभावे अध्येयमिति रूपं कथं भवति? अतः अन्तवत्वस्वीकारे असहाये तस्मिन् इकारे अजन्तत्वस्वीकारात् धातोः अजन्तत्वात् अचोयत् इति सूत्रेण यत्प्रत्यये अधि इ या इति जाते, सार्वधातुकार्धातुकयोः सूत्रेण गुणे अधि ये या इति जाते, इको यणचि इति सूत्रेण यणादेशे सुबादिकार्ये कृते अध्येयमिति रूपं भवति। एवं रीत्या आदिवत्वस्य अन्तवत्वस्य च महाभाष्यकारैः प्रयोजनानि प्रदर्शितानि।